परमजी शक्तितः 2025 मार्च मासः सफलः अभवत्। अत एव मासिक परम निवेदनः पप्रवा 1तः 8 पर्यन्तं परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदं शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। पप्रवा 9 परम जी अस्मिन् परम निवेदने स्वस्य दिव्यं शक्ति देहि। मार्च मासे मम कृते च P3Y कृते लाभप्रदं कृत्वा अस्मिन् मासे मम व्यवसाये, व्यापारे, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिकां सफलतां ददातु। मया स्वदेशः समृद्धः कर्तव्यः। अधिकं धनम् आगच्छति, न्यूनः व्ययः तत्कुरु। धनस्य समुचितरूपेण उपयोगः करणीयः। अहं P3Y प्रचारार्थमपि व्यययिष्यामि। ऋणमुक्तिं ददातु। धनेन प्रगति तथा व्यापारे प्रगति कृत्वा अपि अहं परमजी सन्मुखे तथा च डॉक्टर अजित सन्मुखे विनयशीलः भविष्यामि। P3Y कृते समयं गृह्णामि। चार्टर्ड अकाउण्टेण्ट् इत्यादयः मम पक्षे एव तिष्ठन्ति। गुरुवासरे आयवृद्धि P3Y कक्षायां भागं गृह्णात्। अहं जनान् वक्ष्यामि। आयवृद्धिवर्गे चिकित्साशक्तिसत्र हीलिंग पावर सेशन भविष्यति, यत् कस्यापि रोगात् राहतं दास्यति। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि सिद्धानि भवन्तु। मम लम्बितकार्यं शीघ्रं सम्पन्नं कुर्वन्तु। अस्मिन् मासे अहं यत् पत्र करोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु। यशः ददातु। अहम् अति उत्तमः P3Y प्रचारकः भवितुम् इच्छामि, तथा च परमजी इत्यस्य प्राणिनः अन्वेष्टुम् इच्छामि। मिशन समृद्धि P3Y शक्तितः मम क्षेत्रस्य अन्तः सप्ताहे 1तः 10 घण्टापर्यन्तं जनानां कृते गुड्लक् पत्रकार्ड् प्रदास्यामि। अहं प्रति बुधवासरे, मासस्य अन्तिमबुधवासरे च मम प्रचारकार्यस्य सूचनां डॉक्टर अजिताय करिष्यामि। अहं कृषकान् वदामि, P3Y इत्यस्य शक्तिना अधिकानि सस्यानि भविष्यन्ति। पशूनां दुग्धस्य वर्धते, गुणवत्ता वर्धते, महत्तलाभः भविष्यति। साहसं ददातु। अज्ञातजनानां कृते P3Y इत्यस्य प्रचारार्थ साहसं ददातु। P3Y इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीरः P3Y कर्ता अस्मि। अन्येषाम् अपि करिष्यामि। मार्च मासे अस्मिन् वसन्तऋतौ शरीरं मनः च स्वस्थं भवति। रोगप्रतिरोधकशक्तिः च वर्धते। शीत, मलेरिया, डेङ्ग्यू इत्यादयः रोगाः न भवेयुः। यदि रोगः भवति तर्हि पप्रजलात् दूरं तिष्ठन्तु। मासस्य अन्तिमरविवासरे रोगनिवारण P3Y कक्षायां भागं गृह्णात्। मनः च मम कृते P3Y कृते सुखी कुरु। अहं प्रतिदिनं परम योगं करिष्यामि। त्रिवारं नित्यपरम योगं, त्रिवारं वा अधिकवारं विशेष परम योगं च करिष्यामि। सद्बुद्धिः वर्धयन्तु। सम्यक् शीघ्रं च निर्णयं कुर्वन्तु। अग्रे गच्छामि। मनसि दोषान् निष्कासयन्तु। परम ध्याने दिव्यः अनुभवः भवतु। ऊर्जावान् उत्साही च तिष्ठन्तु। न्यूनसमये अधिकं कार्यं कुर्वन्तु। मया जनहिताय P3Y सार्वजनिककार्यम् अपि कर्तव्यम्। अहं शुक्रवासरे P3Y इंटरनेशनल क्लब मीटिंग, परमजी वचन वाचन एवं परमजी ध्यान कक्षायां भागं गृह्णामि। अहं जनान् वक्ष्यामि। शुक्रवासरस्य वर्गे इच्छापूर्ति पत्र, दुःखनिवारण पत्र च लाभप्रदम् अस्ति। मार्च मासे P3Y इत्यस्य तार्किक प्रचारस्य विशेष बुद्धिः शक्तिं च ददातु।
अहम दैनिकम साप्ताहिक च ऑनलाइन P3Y कक्षा P3Y THF अथवा अन्य शाखा चैनलेषु भागं गृह्णामि। अहम देशे विश्वे च विपत्तिग्रस्तानां जनानां कृते गुड्लक पत्रकार्ड प्रदास्यामि। पत्र परमयोगं च पाठयिष्यामि। तेषां नाम, मोबाइल नंबर, क्षेत्रम् इत्यादि P3Y पीस इत्यत्र गूगल फॉर्म रूपे प्रविशन्ति। द्वौ व्यक्तिस्य P3Y प्रेरक गुरुः भविष्यति। अहं जनानां कृते P3Y इत्यस्य त्रीणि महान् सूत्राणि कथयामि। एकं सत्यं, P3Y शक्तिना सह कार्य कर्तव्यं। जगति एकोऽपि वीथिः नास्ति यस्मिन् P3Y शक्तिः कार्य न करोति। द्वौ पात्रता, प्रामाणिकता, आज्ञापालन, वीरता। हसन भव मां हसन भव। P3Y कक्षासु उपस्थिताः भवन्तु। उमरगामं गच्छन्तु। त्रय जयघोष, उपदेशं विना मोक्षः नास्ति। मम कुले शान्तिः सुखं च भवन्तु। मया अनावश्यक क्रुद्धं न कर्तव्यं। बालकाः अग्रे गच्छन्ति, उत्तमाः भवन्ति। तेषां सम्यक् मार्गदर्शनं प्राप्नुवन्तु। उत्तमं सङ्गतिप्रदात्वम्। अध्ययनेषु स्मृतिशक्तिं वर्धयन्तु। बोर्ड एवं स्पर्धात्मक परीक्षायाः छात्रान् वक्ष्यामि। P3Y शक्तिः अधिका सफलतां दास्यति। परीक्षायाम् उत्तम अंकाः प्राप्स्यथ। मम सद्बुद्धिः ददातु। बालकानां कृते P3Y इत्यस्य 16 संस्कार ददातु। सत्यं शिक्षयतु। अहं प्रतिदिनं बालकान् कुशलविद्यार्थी परं निवेदनं पाठयिष्यामि। परं विद्यामन्त्रस्य दीक्षां च प्रदास्यामि। गृहे धनवृद्धिहेतु परं लक्ष्मीमन्त्रस्य अपि करिष्यामि। P3Y गर्भगीता इति पठिष्यामि। पितृभ्यः शान्तिं ददातु। पितृदोष, वास्तुदोष, सर्वदोषहरे। ग्रहाणां दुष्प्रभावः, शत्रुस्य दुष्टदृष्टिः, हानिकारक संगतिः, भूताः, आर्थिक समस्याः, दुर्घटना, अग्निः, भूकम्पः, तूफानः, प्राकृतिक विपत्तिः, नकारात्मक विचाराः इत्यादयः बाधाभ्यः मम परिवारस्य च रक्षणं कुर्वन्तु। गंभीर स्थितिः न उत्पद्यते। यदि आगच्छति तर्हि अहं P3Y शक्तिना सह पारं करिष्यामि। अधिक P3Y शक्ति इच्छुक कट्टर P3Y कर्ता परमजी इत्यस्य आदेशानुसार उमरगाम PDME यात्रां निरन्तरं करिष्यति। उमरगाम PDME यात्रा कक्षायां भागं गृहीत्वा पितृदोषात् निवारणं भवति। उमरगामे परमजीनां PDME शक्ति, इच्छापूर्ति शक्ति, कुंभ शक्ति स्थापितः अस्ति। अद्भुत शांति प्राप्नोतु। प्रयागराज कुंभ स्नानानन्तरं वा कस्यापि यात्रायाः अनन्तरं वा उमरगाम PDME यात्रायां यात्रा अधिका फलप्रदः भविष्यति। उमरगाम PDME यात्रा पितृशान्ति कक्षा 2025 षोडश रविवासरे प्रातः 9:30 कक्षायाम् अनन्तरं चिकित्साशक्तिविधिः भविष्यति। सर्वेभ्यः रोगिभ्यः सूचयन्तु। यः आगच्छति सः प्राप्स्यति। उमरगाम PDME केन्द्रे आगन्तु ऑनलाइन RSVP करिष्यति। तथा च मोबाइल नंबर +91 88 499 69887 इत्यत्र अपि सूचितं करिष्यति। अहं P3Y पञ्चाङ्गे लिखितान् सर्वान् उत्सवान् वर्ग प्रेमेण आचरिष्यामि। होली मार्च 13, धुलेटी मार्च 14, मासिक शिवरात्रि मार्च 27, अमावस्या मार्च 29, परमजी जुलूस एवं गुड़ी पाड़वा चैत्री नवरात्रि कक्षा प्रारंभ मार्च 30,
प्रातः 8:00 मार्च मासस्य प्रारब्ध परमजि भवद्भ्यः अर्पणम्। मम भाग्यं भद्रं कुरु। अस्य कारणात् अहम् एतत् मासिकं परं निवेदनं द्वयो वा अधिकेभ्यः जनेभ्यः प्रसारयिष्यामि। अहम् अस्मिन् मासे उत्तमं कार्यं करिष्यामि। P3Y कार्यकर्तॄणां सेवां करिष्यामि। तेषां प्रति सम्मानं करिष्यामि। सर्वेषां प्रति च उत्तमं व्यवहारं करिष्यामि। P3Y केन्द्रं स्वच्छं करिष्यामि। परमजीस्य आज्ञाम् अनुसरिष्यामि। वर्तमानसमये अपेक्षया मां सुखी, समृद्धं, शान्तं, स्वस्थम्, आनन्दितं, शक्तिशालीं, वीरं, विनयशीलं च कुरु। मम मार्च मासः P3Y शक्ति इत्यनेन उत्तमं परिताम्। आवश्यकता अनुसार रोगे संकटे मार्गदर्शन हेतु डॉक्टर अजित मोबाइल नंबर +91 98 98 77 2036 संपर्कं करिष्यामि। तथा च अहं डॉक्टर अजित इत्यस्य आज्ञानुसारं भविष्यामि। पप्रवा 10 इच्छा पूर्णा भवति। परमजि प्रति धनं यस्मिन् मुद्रायां भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्ति दास्यामि। अथवा परमजि 1 लीटर् जलं वा 1 पुष्पं वा अर्पयामि। पप्रवा 11 इच्छा पूर्णा भवति तदा अहम् एकपकर् मध्ये गुड्लक् पप्र कार्ड् 1 नूतनस्य व्यक्तिं प्रदास्यामि। अहम् एकम् ऑनलाइन P3Y कक्षायां भागं गृह्णामि। P3Y वेबसाइट p3ythf.com अहं गमिष्यामि। अहं मम चमत्कारिकं P3Y अनुभवं वाट्सएप तः 1-2 मिनिट् मध्ये प्रेषयिष्यामि। मम गृहे P3Y परम ज्ञान पत्रिका द्वितीयवर्षस्य 6th अंकः P3Y शक्ति से पुरुष विकास हिंदी गुजराती प्राप्स्यामि। एषः पत्रिकायाः वार्षिक सदस्यः भविष्यति इति मासिक परम निवेदनम् एवं तस्य फलं परमजि भवद्भ्यः अर्पणम्।